नमो भगवते वासुदेवाय। अथ द्वाविंशोऽध्यायः। श्रीशुक उवाच। मित्रेयुश्च दिवोदासाच् च्यवनस्तत्सुतो नृप। सुदासः सह देवोऽथ सोमको जन्तुजन्मकृत्। तस्य पुत्रशतं तेषां यवीयान् पृषतः सुतः। द्रुपदो द्रौपदी तस्य धृष्टद्युम्नादयः सुताः। धृष्टद्युम्नादधृष्टकेतुर्भार्म्याः पञ्चालका इमे। योजमीढसुतो ह्यन्यरिक्षः संवरणस्ततः। तपत्यां सूर्यकन्यायां कुरुक्षेत्रपतिः कुरुः। परीक्षित्सुधनुर्जह्नुर्निषधास्वः कुरोः सुताः। सुहोत्रो भूतसुधनुषश्च्यवनोऽथ ततः कृति। वसुस्तस्योपरिचरो बृहद्रथमुखास्ततः। कुशाम्बमत्स्यप्रत्यग्र चेदिपाद्याश्च चेदिपाः। बृहद्रथात् कुशाग्रो भूदृषभस्तस्य तत्सुतः। यज्ञे सत्यहितोपत्यं पुष्पवांस्तत्सुतो जहुः। अन्यस्यां चापि भार्यायां सकले द्वे बृहद्रथात्। ते मात्रा बहिरुत्सृष्टे जरया चाभिसन्धिते। जीवजीवेति क्रीडन्त्या जरासन्धो भवत्सुतः। ततश्च सह देवोऽभूत् सोमापिर्यच्छ्रुतस्रवाः। परीक्षिदनपत्योऽभूत् सुरथो नाम जाह्नवः। ततो विदुरथस्तस्मात् सार्वभौमस्ततोऽभवत्। जयसेनस्तत्तनयो राधिकोऽतो युतो ह्यभूत्। ततश्च क्रोधनस्तस्माद् देवातिथिरमुष्य च। ऋष्यस्तस्य दिलीपोऽभूत् प्रतीपस्तस्य चात्मजः। देवापि हि सन्तनुस्तस्य बाह्लिक इति चात्मजाः। पितृराज्यं परित्यज्य देवापि स्तुवनं गतः। अभवच्छन्तनु राजा प्राङ्महाभिषसंगितः। यं यं कराभ्यां स्पृशति जीर्णं यौवनमेति सः। शान्तिमाप्नोति चैवाग्र्यां कर्मणा तेन सन्तनुः। समाद्वादश तद्राज्ये नववर्ष यदा विभुः। सन्तनुर्ब्राह्मणैरुक्तः परिवेत्तायमग्रभुक्। राज्यं देह्यग्रजायासु पुरराष्ट्रविवृद्धये। एवमुक्तो द्विजैर्ज्येष्ठं छन्दयामास सोऽब्रवीत्। तन्मन्त्रिप्रहितैर्विप्रैर्वेदाद्बिभ्रंसितो गिरा। वेदवादातिवादान् वै तदा देवो बबर्षः। देवापिर्योगमास्थाय कलापग्राममाश्रितः। सोमवंशे कलौ नष्टे कृतादौ स्थापयिष्यति। बाल्हीकात् सोमदत्तोऽभूद् भूरिर्भूरिश्रवास्ततः। सलश्च सन्तनोरासीद् गङ्गायां भीष्म आत्मवान्। सर्वधर्मविदां श्रेष्ठो महाभागवतः कविः। वीरयूथाग्रणीर्येन रामोऽपि युधितोषितः। सन्तनोर्दासकन्यायां जज्ञे चित्राङ्गदः सुतः। विचित्रवीर्यश्चावरजो नाम्ना चित्राङ्गदो हतः। यस्यां पराशरात् साक्षादवतीर्णो हरेः कला। वेदगुप्तो मुनिः कृष्णो यतोऽहमिदमध्यगाम्। हित्वा स्वशिष्यान् पैलादीन् भगवान् बादरायणः।
मह्यं पुत्राय शान्ताय परं गुह्यमिदं जगौ विचित्रवीर्योऽथोवाह काशीराजसुते बलात् स्वयंवरादुपानीते अम्बिकां बालिके उभे तयोरासक्तहृदयो गृहीतो यक्ष्मणामृतः क्षेत्रे प्रजस्य वै भ्रातुर्मात्रोक्तो बादरायणः धृतराष्ट्रं च पाण्डुं च विदुरं चाप्यजीजनत् गान्धार्यां धृतराष्ट्रस्य यज्ञे पुत्रशतं नृप तत्र दुर्योधनो ज्येष्ठो दुःसला चापि कन्यका शापान्मैथुनरुद्धस्य पाण्डोः कुन्त्यां महारथाः जाता धर्मानिलेन्द्रेभ्यो युधिष्ठिरमुखास्त्रयः नकुलः सहदेवश्च माद्र्यां नासत्यदस्रयोः द्रौपद्यां पञ्चभ्यः पुत्रास्ते पितरो भवन् युधिष्ठिरात् प्रतिबिन्ध्यः श्रुतसेनो वृकोदरात् अर्जुनाच्छ्रुतकीर्तिस्तु शतानीकस्तु नाकुलिः सहदेवसुतो राजन् श्रुतकर्मा तथा परे युधिष्ठिरात्तु पौरव्यां देवकोऽथ घटोत्कचः भीमसेनाद्धिडिम्बायां काल्यां सर्वगतस्ततः सहदेवात् सुहोत्रं तु विजया सूतपार्वती करेणुमत्यां नकुलो निरमित्रं तथार्जुनः इरावन्तमुलूप्यां वै सुतायां बभ्रुवाहनं मणिपूरपतेः सोऽपि तत्पुत्रः पुत्रिकासुतः तव तातः सुभद्रायामभिमन्युरजायत सर्वातिरथजिद्वीर उत्तरायां ततो भवान् परीक्षीणेषु कुरुषु द्रोणेर्ब्रह्मास्त्रतेजसा त्वं च कृष्णानुभावेन सजीवो मोचितोऽन्तकात् तवेमे तनयास्तात जनमे जयपूर्वकाः श्रुतसेनो भीमसेन उग्रसेनश्च वीर्यवान् जनमे जयस्त्वां विदित्वा तक्षकान्निधनं गतं सर्पान् वै सर्पयागाग्नौ सहोष्यतिरुषान्वितः कावशेयं पुरोधाय तुरं तुरगमेधयात् समन्तात् पृथिवीं सर्वां जित्वा यक्षति चाध्वरैः तस्य पुत्रः शतानीको याज्ञवल्क्यात्रयीं पठन् अस्त्रज्ञानं क्रियाज्ञानं शौनकात् परमेष्यति सहस्रानीकस्तत्पुत्रस्ततश्चैवाश्वमेधजः असीमकृष्णस्तस्यापि नेमिचक्रस्तु तत्सुतः गजाह्वये हृते नद्या कौशाम्ब्यां साधुवत्स्यति उक्तस्ततश्चित्ररथस्तस्मात् कविरथः सुतः तस्माच्च वृष्टिमांस्तस्य सुषेणोऽथ महीपतिः सुनीथस्तस्य भविता नृचक्षुर्यत्सुखी नलः परिप्लवः सुतस्तस्मान् मेधावी सुनयात्मजः नृपञ्जयस्ततो दूर्वस्तिमिस्तस्माज्जनिष्यति तिमेर्बृहद्रथस्तस्माच् शतानीकः सुदासजः शतानीकात् दुर्दमनस्तस्यापत्यं बहीनरः दण्डपाणिर्निमिस्तस्य क्षेमको भविता नृपः ब्रह्मक्षत्रस्य वै प्रोक्तो वंशो देवर्षिसत्कृतः क्षेमकं प्राप्य राजानं संस्थां प्राप्स्यति वै कलौ अथमागधराजानो भवितारो वदामि ते
भविता सह देवस्य मार्जारिर्यच्छ्रुतस्रवाः ततो युतायुस्तस्यापि निरमित्रोऽथ तत्सुतः सुनक्षत्रः सुनक्षत्राद् बृहत्सेनोऽथ कर्मजित् ततः श्रितञ्जयाद् विप्रः शुचिस्तस्य भविष्यति क्षेमोऽथ सुब्रतस्तस्माद् धर्मसूत्रः समस्ततः द्युमत्सेनोऽथ सुमतिः सुबलो जनिता ततः सुनीथः सत्यजिदथ विश्वजिद्यदरिपुञ्जयः बार्हद्रथाश्च भूपाला भाव्याः साहस्रवत्सरम्। श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां नवमस्कन्धे द्वाविंशोऽध्यायः।